प्रिय भक्तों, आज का यह दिन आपके जीवन में एक अद्भुत परिवर्तन लाने वाला है, क्योंकि आज हम आपको वह शिव महामंत्र सुनाने जा रहे हैं जिसे केवल एक बार सुन लेना ही पर्याप्त है। इस मंत्र की शक्ति इतनी प्रबल है कि प्रिय यह भक्तों, आपके पुत्र के आज हम जीवन की आपको दिशा बदल देवों जाएगी। के देव महादेव एक बार भगवान सुनने भोलेनाथ का मात्र एक से ऐसा ही चमत्कारी पुत्र को मंत्र एक अदृश्य बताने जा रक्षा रहे कवच हैं, प्राप्त हो जिसके जाता मात्र है, 108 जो बार उसे बुरी नजर, जाप श्रवण बुरे से ग्रहों और भोलेनाथ हर हर प्रकार की परेशानियों को दूर नकारात्मक करते हैं ऊर्जा से बचाता और हर है। बिगड़े कार्य को सफल बनाते लेकिन हैं। ध्यान रहे, आज इस हम मंत्र आपको को आधा जो मंत्र अधूरा बताने सुनने जा से रहे हैं इसका बुरा उसका प्रभाव मात्र पड़ेगा। जाप श्रवण से इसलिए मंत्र भगवान को शिव पूरा की कृपा आप पर 108 सदैव बनी बार जरूर रहेगी। सुनें। आपके जी आपका पुत्र धन, यश, सफलता और स्थिरता की ओर अग्रसर होता है। अगर आपके जीवन में धन की कमी, नौकरी या व्यापार में बाधा इस मंत्र या जाप संतान कर के लेते भविष्य हैं। को बस लेकर आपको चिंता है, इस मंत्र तो को आज का यह अपने घर महामंत्र दुकान उस पर चिंता का मोबाइल फोन अंत पर करने चलाकर वाला छोड़ है। देनी है और ध्यान रहे, भगवान इस मंत्र शंकर श्रवण करुणा पूरा के 108 बार सागर हैं। करनी है। इससे भी अधिक कर सके वे तो भक्त की एक दोबारा से वीडियो पुकार चला पर दें। प्रसन्न हो वीडियो जाते पसंद हैं। आए तो दिल से लाइक जरूर और करें जब कोई और माता हमारे चैनल या को सब्सक्राइब पिता अवश्य अपने करें। पुत्र के लिए कमेंट में महादेव से हर हर कुछ महादेव लिखना मांगता ना है, भूलें। तो भोलेनाथ मंत्र कभी मना इस नहीं प्रकार करते। है। यह मंत्र न केवल पुत्र को सुरक्षा और धन का आशीर्वाद देता है, बल्कि पूरे परिवार में सकारात्मक ऊर्जा और सुख शांति लाता है। जीवन में कभी भी तो अब आंखें धन की बंद समस्या नहीं कीजिए, होगी। मन को इस शांत मंत्र के कीजिए जाप और श्रवण अपने से पुत्र आपके की घर छवि में ध्यान में सदैव लाइए। सुख समृद्धि बनी रहेगी। फिर पूरे तो आइए विश्वास हम और श्रद्धा से महादेव का यह चमत्कारी महामंत्र सुनिए। और ध्यान रहे, वीडियो को लाइक करके चैनल को सब्सक्राइब करें और कमेंट में जय सूर्य देव लिखना ना भूलें। अब मंत्र का जाप आरंभ करें। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम। आपके मन में जो पाने की इच्छा है वो पूर्ण हो जाएगी। भगवान शिव के इस मंत्र के जाप श्रवण से आपके जीवन से पैसों की समस्या पर में दूर हो जाएगी। पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ओम त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृता। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। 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 ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्ये मामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। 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 ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम्। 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 उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्।